हम आगे बढ़ेंगे। रामः दशरथस्य पुत्रः। रामः कस्य पुत्रः? रामः दशरथस्य पुत्रः। कृष्णः वसुदेवस्य पुत्रः। कृष्णः कस्य पुत्रः? कृष्णः वसुदेवस्य पुत्रः। रामः सीतायाः पतिः। रामः कस्याः पतिः? रामः सीतायाः पतिः। लक्ष्मणः ऊर्मिलायाः पतिः। लक्ष्मणः कस्याः पतिः? लक्ष्मणः ऊर्मिलायाः पतिः। कृष्णः रुक्मिण्याः पतिः। कृष्णः कस्याः पतिः? कृष्णः रुक्मिण्याः पतिः। वसुदेवः देवकी। वसुदेवः कस्याः पतिः? वसुदेवः देवक्याः पतिः। तमाम। दिल्ली भारतस्य राजधानी। दिल्ली कस्य राजधानी? दिल्ली भारतस्य राजधानी। लखनऊ कस्य राजधानी? लखनऊ उत्तर प्रदेशस्य राजधानी। बेंगळूरु कस्य राजधानी? बेंगळूरु कर्नाटकस्य राजधानी। बहु समीचीनम्। वाल्मीकिः रामायणस्य लेखकः। वाल्मीकिः कस्य लेखकः? वाल्मीकिः रामायणस्य लेखकः। व्यासः महाभारतस्य लेखकः। व्यासः कस्य लेखकः? व्यासः महाभारतस्य लेखकः। उत्तमम्। वयम् इदानीम् एकम् अभ्यासं कुर्मः। अहम् एकं कोष्टकं दर्शयामि, सर्वे अभ्यासं कुर्मः। दशरथः पुत्रः रामः। दशरथस्य पुत्रः रामः। वदन्तु। दशरथस्य पुत्रः रामः। उत्तमम्। शिवस्य पुत्रः गणेशः। वसुदेवस्य पुत्रः कृष्णः। रावणस्य पुत्रः मेघनादः। रामस्य पुत्रः लवः। धृतराष्ट्रस्य पुत्रः दुर्योधनः। अर्जुनस्य पुत्रः अभिमन्युः। रघुवंशस्य लेखकः कालिदासः। रघुवंशस्य लेखकः कालिदासः। रामायणस्य लेखकः वाल्मीकिः। महाभारतस्य लेखकः व्यासः। हर्षचरितस्य लेखकः बाणः। कर्णभारस्य लेखकः भासः। उत्तमम् उत्तमम्। सीतायाः पतिः रामः। वदन्तु। सीतायाः पतिः रामः। ऊर्मिलायाः पतिः लक्ष्मणः। सत्यभामायाः पतिः कृष्णः। पार्वत्याः पतिः शिवः। देवक्याः पतिः वसुदेवः। मंडोदर्याः पतिः रावणः। दमयन्त्याः पतिः नलः। यदि कोई शब्द अकारांत नहीं है तो हम उस शब्द के अंत में महोदय शब्द का प्रयोग कर सकते हैं। जैसे गांधी गांधी महोदयस्य। हिलरी हिलरी महोदयस्य। अब्दुल्ला अब्दुल्ला महोदयस्य। इसी प्रकार महिला के लिए महोदया शब्द जोड़ेंगे। जैसे रेणु रेणु महोदयायाः। अमीनबी अमीनबी महोदयायाः। मेरी मेरी महोदयायाः। महोदय के स्थान पर महाभाग, महाशय इत्यादि शब्दों का भी प्रयोग किया जा सकता है।
जैसे गांधी गांधी महाभागस्य, हिलरी हिलरी महाभागस्य, रेणु रेणु महाभागायाः, अमीनबी अमीनबी महाभागायाः। अद्यापि एकस्य सुभाषितस्य अभ्यासं कुर्मः। भवन्तः इदानीं सुभाषितं शृण्वन्तु। अयं निजः परो वेति गणना लघुचेतसाम्, उदारचरितानां तु वसुधैव कुटुम्बकम्। अयं निजः परो वेति गणना लघुचेतसाम्, उदारचरितानां तु वसुधैव कुटुम्बकम्। वसुधैव कुटुम्बकम्। वसुधैव कुटुम्बकम्। इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवम् अस्ति। लोके द्विविधाः जनाः भवन्ति। केचन लघुमनस्काः, ते चिन्तयन्ति एषः मम जनः, एषः मम जनः न इति चिन्तयन्ति। अन्ये केचन सन्ति महात्मानः, उदारचरिताः, ते चिन्तयन्ति जगत् एव मम कुटुम्बः, लघुकुटुम्बः। तेषां दृष्ट्या समग्रः प्रपञ्चः एव मम कुटुम्बः। सज्जनाः एवं चिन्तनं कुर्वन्ति। यह